भगवते वासुदेवाय। सप्तमस्कन्धः अथ द्वितीयोऽध्यायः। नारद उवाच, भ्रातर्येवं विनिहते हरिणा क्रोरमूर्तिना हिरण्यकशिपुराजन् पर्यतप्यदृशा शुचा। आह चेदं रुषा घूर्णः सन्दष्टदशनच्छदः। कोपोज्ज्वलदभ्यां चक्षुर्भ्यां निरीक्षन् धूम्रमम्बरां। करालदंष्ट्रोग्रदृष्ट्या दुष्प्रेक्षभ्रुकुटिमुखः शूलमुद्यम्य सदसि दानवानिदमब्रवीत्। भो भो दानवदैतेया द्विमूर्धस्त्र्यक्षसंबर। शतबाहो हयग्रीव नमुचे पाक इल्वल। विप्रचित्ते मम वचः पुलोमन् शकुनादयः। शृणुतानन्तरं सर्वे क्रियतामासुमाचिरं। सपत्नैर्घातितः क्षुद्रैर्भ्राता मे दयितः सुहृत्। पार्ष्णिग्राहेण हरिणा समेनाप्युपधावनैः। तस्य त्यक्तस्वभावस्य घृणेर्मायावनौकसः। भजन्तं भजमानस्य बालस्यैवास्थिरात्मनः। मच्छूलभिन्नग्रीवस्य भूरिणा रुधिरेण वै। रुधिरप्रियं तर्पयिष्ये भ्रातरं मे गतव्यथः। तस्मिन् कूटे हिते नष्टे कृत्तमूले वनस्पतौ। विटपा इव शुष्यन्ति विष्णुप्राणादिवौकसः। तावद्यातभुवं यूयं विप्रक्षत्रसमेधितां। सूदयध्वं तपोयज्ञ स्वाध्यायव्रतदानिनः। विष्णुर्द्विजक्रियामूलो यज्ञो धर्ममयः पुमान्। देवर्षिपितृभूतानां धर्मस्य च परायणं। यत्र यत्र द्विजागावो वेदावरणाश्रमाः क्रियाः। तं तं जनपदं यात सन्दीपयत वृश्चत। इति ते भर्तृनिर्देश मादाय शिरसादृताः। तथा प्रजानां कदनं विदधुः कदनप्रियाः। पुरग्रामव्रजोद्यान क्षेत्रारामाश्रमाकरान्। खेटखर्वटघोषांश्च ददधुः पत्तनानि च। केचित् खनित्रैर्बिभिदुः सेतुप्राकारगोपुरान्। आजीव्यांश्चिच्छिदुर्वृक्षान् केचित् परशुपाणयः। प्रादहन् शरणान्यन्ये प्रजानां ज्वलितोन्मुखैः। एवं विप्रकृते लोके दैत्येन्द्रानुचरैर्मुहुः। दिवं देवाः परित्यज्य भुवि चेरुरलक्षिताः। हिरण्यकशिपुर्भ्रातुः सम्परीतस्य दुःखितः। कृत्वा कटोदकादीनि भ्रातृपुत्रान् सान्त्वयत्। शकुनिं संबरं धृष्टं भूतसन्तापनं वृकं। कालनाभं महानाभं हरिश्मश्रुमथोत्कचं। तन्मातरं रुषाभानुं दितिं च जननीं गिरा। सलक्षणया देशकालज्ञ इदमाह जनेश्वर। हिरण्यकशिपुरुवाच, अम्बाम्बहे वधूः पुत्रा
वीरं मार्हथ शोचितुं रिपोरभिमुखे श्लाघ्यः शूराणां वध ईप्सितः भूतानामिह संवासः प्रपायामिव सुव्रते दैवेनैकत्र नीताना मुन्नीतानां स्वकर्मभिः। नित्य आत्मा व्ययः शुद्धः सर्वगः सर्ववित्परः धत्ते सावात्मनो लिंगं मायया विसृजन् गुणान् यथां भाषा प्रचलता तरवोपि चला इव चक्षुषा भ्राम्यमाणेन दृश्यते चलतीव भूः। एवं गुणैर्भ्राम्यमाणे मनस्य विकलः पुमान् याति तत्साम्यतां भद्रे ह्यलिंगो लिंगवानिव। एष आत्मविपर्यासो ह्यलिंगे लिंगभावना एष प्रिया प्रियैर्योगो वियोगः कर्म संसृतिः। संभवश्च विनाशश्च शोकश्च विविधः स्मृतः अविवेकश्च चिन्ता च विवेका स्मृतिरेव च अत्राप्युदाहरन्तीम मितिहासं पुरातनं यमस्य प्रेतबन्धूनां संवादं तं निबोधत। उसी नरेश्वभूतराजा सुयज्ञ इति विश्रुतः सपत्नैर्निहतो युद्धे ज्ञातयस्तमुपासत। विशीर्णरत्नकवचं विभ्रष्टाभरणस्रजं शरनिर्भिन्नहृदयं शयानमसृगाविलं प्रकीर्णकेशं ध्वस्ताक्षं रभसा दष्टदच्छदं रजः कुण्ठमुखाम्भोजं छिन्नायुधभुजं मृधे। उसी नरेन्द्रं विधिना तथा कृतं पतिं महेश्यः प्रसमीक्ष्य दुःखिताः हताः स्मनाथेति करैरुरोभृशं घ्नन्त्यो मुहुस्तत्पदयोरुपापतन्। रुदात्य उच्चैर्दयिताङ्घ्रिपङ्कजं सिञ्चन्त्य अस्रैः कुचकुङ्कुमारुणैः विस्रस्तकेशाभरणाः शुचं नृणां सृजन्त्य आक्रन्दनया विलेपिरे। अहो विधात्रा करुणेन नः प्रभो भवान् प्रणीतो दृगगोचरां दशाम् उसी नराणामसि वृत्तिदः पुरा कृतोऽधुना येन शुचां विवर्धनः। त्वया कृतज्ञेन वयं महीपते कथं विनाश्याम सुहृत्तमेन ते तत्रानुयानं तव वीरपादयोः शुश्रूषतीनां दिशयात्रयास्यसि। एवं विलपतीनां वै परिगृह्यमृतं पतिम् अनिच्छतीनां निर्हार मरकोस्तं सन्न्यवर्तत। तत्र प्रेतबन्धूना माश्रुत्य परिदेवितम् आहतान् बालको भूत्वा यमः स्वयमुपागतः। यम उवाच अहो अमीषां वयसाधिकानां विपश्यतां लोकविधिं विमोहः।
यत्रागतस्तत्र गतं मनुष्यं स्वयं सधर्मा अपि शोचन्त्यपार्थम्। अहो वयं धन्यतमायदत्र त्यक्ताः पितृभ्यां न विचिन्तयामः। अभाक्ष्यमाणा अबलावृकादिभिः सरक्षिता रक्षति यो हि गर्भे। य एच्छये सः सृजतीदमव्ययो य एव रक्षात्यवलुम्पते च यः। तस्याबलाः क्रीडनमाहुरीषितुश्चराचरं निग्रहसङ्ग्रहे प्रभुः। पथेच्युतं तिष्ठति दिष्टरक्षितं गृहे स्थितं तद्विहतं विनश्यति। जीवात्यनाथोऽपि तदीक्षितो वने गृहेऽपि गुप्तोऽस्य हतो न जीवति। भूतानि तैस्तैर्निजयोनि कर्मभिर्भवन्ति काले न भवन्ति सर्वशः। न तत्र आत्मा प्रकृतावपि स्थितस्तस्या गुणैरन्यतमो निबध्यते। इदं शरीरं पुरुषस्य मोहजं यथा पृथग् भौतिकमीयते गृहम्। यथोदकैः पार्थिवतैजसैर्जनः कालेन जातो विकृतो विनश्यति। यथा नलो दारुषु भिन्नयते यथा नीलो देहगतः पृथक् स्थितः। यथा नभः सर्वगतं न सज्जते तथा पुमान् सर्वगुणाश्रयः परः। सुयज्ञो नन्वयं सेते मूढायमनुशोचथ। यः श्रोता योऽनुवक्तेह स न दृश्येत कर्हि चेत्। न श्रोता नानुवक्तायं मुख्योऽप्यत्र महानसुः। यस्त्विहेन्द्रियवानात्मा स चान्यः प्राणदेहयोः। भूतेन्द्रियमनुलिङ्गान् देहानुच्चावचान् विभुः। भजत्युत्सृजति ह्यन्यस्तच्चापि स्वेन तेजसा। यावल्लिङ्गान्वितो ह्यात्मा तावत्कर्म निबन्धनं ततो विपर्ययः क्लेशो मायायोगोऽनुवर्तते। वितथाभिनिवेशोऽयं यद्गुणेष्वर्थदृग्वचः। यथा मनोरथः स्वप्नः सर्वमैन्द्रियकं मृषा। अथ नित्यमनित्यं वा नेह शोचन्ति तद्विदः। नान्यथा शक्यते कर्तुं स्वभावः शोचतामिति। लुब्धको विपिने कश्चित् पक्षिणां निर्मितोऽन्तकः। वितत्य जालं विदधे तत्र तत्र प्रलोभयन् कुलिङ्गमिथुनं तत्र विचरत्समदृश्यत। तयोः कुलिङ्गी सहसा
लुब्धकेन प्रलोभिता। सा सज्जतस्य च स्तन्त्यां महिषी कालयन्त्रिता, कुलिंगस्तां तथा पन्नां निरीक्ष्य भृशदुःखितः। स्नेहादकल्पः कृपणः कृपणां पर्यदेवयत्। अहो अकरुणो देवः स्त्रिया करुणया विभुः, कृपणं मानुषो चन्त्या दीनया किं करिष्यति। कामं नयतु मां देवः किमर्धेनात्मनो हि मे, दीनेन जीवता दुःख मनेन विधुरायुषा। कथं त्वजातपक्षांस्तान् मातृहीनान् बिभर्म्यहं, मन्दभाग्याः प्रतीक्षन्ते नीडे मे मातरं प्रजाः। एवं कुलिङ्गं विलपन्तमारात् प्रिया वियोगातुरमश्रुकण्ठं, स एव तं शाकुनिकः शरेण विव्याधकालप्रहितो विलीनः। एवं यूयमपश्यन्त्य आत्मापायमबुद्धयः, नैनं प्राप्स्यथ शोचन्त्यः पतिं वर्षशतैरपि। हिरण्यकशिपुरुवाच, बाल एवं प्रवदति सर्वे विस्मितचेतसः, ज्ञातयो मे निरे सर्व मनित्यमयथोत्थितम्। यम एतदुपाख्याय तत्रैवान्तरधीयत, ज्ञातयोऽपि सुयज्ञस्य चक्रुर्यत्साम्परायिकं। ततः शोचतमायूयं परं चात्मानमेव च, क आत्मा कः परो वात्र, स्वीयः पारक्य एव वा। स्वपराभिनिवेशेन विना ज्ञानेन देहिनान्। नारद उवाच, इति दैत्यपतेर्वाक्यं दितिराकर्ण्य शश्नुषा, पुत्रशोकं क्षणात् त्यक्त्वा तत्त्वे चित्तमधारयत्। ॐ जय जय श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां सप्तमस्कन्धे द्वितीयशोकापनयनं नाम द्वितीयोऽध्यायः। श्रीकृष्णार्पणमस्तु।